संस्कृतमातरम् वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। सत्यं वद धर्मं चर स्वाध्यायाभ्यामरमणः सत्यान प्रमदितव्यं धर्मान प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यानि अनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि। नमः। किं भवत्यः सर्वाः संस्कृतं जानन्ति वा? वयं स्वल्पं संस्कृतं जानीमः। किं भवत्यः सर्वाः संस्कृतं पठितुं जानन्ति वा? आम्, वयं संस्कृतं पठितुं जानीमः। किं भवत्यः सर्वाः संस्कृतं लेखितुं जानन्ति वा? आम्, वयं संस्कृतं लेखितुं जानीमः। संस्कृतशिक्षणस्य किं महत्त्वम् इति कृपया वदन्तु। संस्कृतशिक्षणस्य महत्त्वम् उद्दिश्य वयम् इदानीं नृत्यप्रदर्शनं कुर्मः। प्रणाम्य शिरसा देवौ पितामहमहेश्वरौ नाट्यशास्त्रं प्रवक्ष्यामि ब्रह्मणाय दुदाहृतम् देवतानां शिरस्तस्तु गुरुनामस्य संस्थितः वक्षस्थश्चैव विप्राणां शेषे त्वनियमोद्भवे विष्णुशक्ति समुत्पन्ने चित्रवर्णे महीतले अनेकरत्न संपन्ने भूमिदेवी नमोस्तुते समुद्रवसने देवी पर्वतस्थलमण्डले नाट्यं करिष्ये भूदेवी पादगतं क्षमस्व मे। संस्कृतस्य रक्षणाय बद्धपरिकरा वयं संस्कृतेः प्रवर्धनाय दृढनिधिर्भवेदिदं संस्कृतस्य रक्षणाय बद्धपरिकरा वयम् संस्कृतस्य महिमवर्णनेन नास्ति साधितं सततसम्भाषणेन तस्य जीवनं स्थिरं जनमुखेन भाषितं ननु जगति जीवितं राजते चिरं समस्तराष्ट्रमान्यतास्पदं संस्कृतस्य रक्षणाय बद्धपरिकरा वयम् संस्कृतस्य सेवनं मातृसेवासमं तेन सम्भाषणं वाङ्मातृपूजनं मातृभिः प्रवर्तनेन मातृभाषापरं सरलसम्भाषणेन लसति बालादृतं संस्कृतस्य रक्षणाय बद्धपरिकरा वयम् राजपोषणपुरनीतमिदं वैभवं लोकशक्तिकेन्द्रितं स्थास्यतेह केवलं शिक्षकास्तदर्थमेव त्यागशालिनः स्युः संस्कृतोज्जीवनाय प्राप्तजीवनं ध्रुवं संस्कृतस्य रक्षणाय बद्धपरिकरा वयं संस्कृतेः प्रवर्धनाय दृढनिधिर्भवेदिदं संस्कृतस्य रक्षणाय बद्धपरिकरा वयम्